वनस्पत्युद्भवे दिव्यं नानागन्धायुक्तं मनोहरमग्रयामि आग्रेयं सर्वदेवानां धूपोऽयं प्रत्युगृह्यताम् आकाशदीपदेव्यै नमो नमः धूपमाग्रापयामि साक्षात् दीपं दर्शयामि यथाशक्ति नैवेद्यं अमृतपानीयं समर्पयामि ताम्बूलं मुखसुतीर्थं ताम्बूलं समर्पयामि विजित्य धीराः नामानि कृत्वा विवदन्यदाप्तेः घृतवरिसहसैत्सकर्पूरसकलैः सदा नीराजनमाया दत्तम् आनन्दगृहोणवरदो भवः। ओम आकाशदीपदेव्यै नमो नमः त्र्यम्बकेश्वरस्वामिने नमः दामोदराय नमः आनन्दकर्पूर नीरा घृतवरिसहसैश्च कर्पूरसकलैः सदा आकाशदीपदेव्यै अनुग्रह करुणाकटाक्ष फलसिद्धिरस्तु आयुरारोग्य ऐश्वर्यार्थं मनोभीष्टफलसिद्ध्यर्थं पुत्रपौत्राभिवृद्ध्यर्थं कार्तीकमास संपूर्णफलसिद्ध्यर्थं कार्तीकदीपदेवता अनुग्रह आकाशदीपदेवता अनुग्रह करुणाकटाक्ष सिद्धिरस्तु आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु कार्तीकमास संपूर्णफलसिद्धिरते లోపల పెట్టేసారి సర్దుకుందాం గడిగిరి కొంచెం పెద్ద అయిపోయింది అందరూ పెట్టేస్తుంటే లోపల మరి అందుకే తొందర మీకు పిలిచాను మరెందుకు రెండు మూడు టేబుల్ పెట్టేస్తాను ఎలాంటి ఖాళీ పెంచారు ఓం దీపదేవి నమో నమః యథాస్థానముద్వాసయామి ఓకే ఓకే ओम त्र्यंबकं यदामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकेश्वर स्वामिने नमः ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् कार्तीक दामोदराय नमो नमः कार्तीक दामोदर सहित त्र्यंबकेश्वर स्वामी देवता आकाश दीपदेव्यै नमो नमः अनुग्रह करुणाकटाक्ष फलसिद्धि द्वारा आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तुष्टकाम्यार्थ फलसिद्धिरस्तु कार्तीक मास संपूर्ण फल सिद्धिरस्तु ओम नमः शिवाय।